अद्य वयं रचनाकौशल्यस्य अध्ययनं करिष्यामः। श्रवणं, वाचनं, पठनं, लेखनं च भाषायाः 4 कौशलानि सन्ति। लेखनकौशलस्य साहाय्येन वयं स्वविचारान् व्यक्तुं शक्नुमः। लेखनाय शब्दभण्डारः आवश्यकः। वाक्यरचना अपि ज्ञातव्या। चित्रवर्णनं लेखनकौशलं वर्धयति। चित्राणि दृष्ट्वा वस्तूनां नामानि ज्ञायन्ते। सिंहः, श्वानः, मार्जारः, वानरः इत्यादीनि नामानि पठामः। एकवचनं, द्विवचनं, बहुवचनम् इति रूपाणि भवन्ति। मयूरः, काकः, शुकः, कोकिलः इत्यादीनि पक्षिणां नामानि सन्ति। गृहवस्तूनि यथा पात्रं, घटः, चमसः इत्यादि। शब्दानां साहाय्येन वाक्यानि रचयामः। शिक्षकः, कृषकः, वैद्यः इत्यादयः जनाः सन्ति। अव्ययानि यथा उपरि, अधः, समीपे इत्यादीनि वाक्येषु प्रयुज्यन्ते। चित्रं दृष्ट्वा वाक्यानि लिखामः। धन्यवादः। पुनर्मिलामः।